तटिल्लेखा तन्वीं तपनसि शिवैश्वानरमयीं निषण्णां षण्णामप्युपरि कमलानां तव कलां महापद्माटव्यामृदितमलमायेन मनसा महान्तः पश्यन्तो दधति परमाह्लादलारीं भवानि त्वं दासेमयि वितरदृष्टिं सकरुणाम् इतिं स्तोतुं वाञ्छन् कथयति भवानि त्वमिति यः तदैव त्वम् तस्मै दिशसि निजसायुज्यपदवीम् मुकुन्द ब्रह्मेन्द्रस्फुटमकुटनीराजितपदाम् त्वया हृत्वा वामम् वपुरपरितृप्तेन मनसा शरीराद्धं शम्भोरपरमपि शङ्के हुतमभूत् यदि तद्वद्रूपं सकलमरुनाभं त्रिनयनं कुचाभ्यामानं कुटिलशिचूडालमकुटम् जगत्सूते धाता हरिरवतिरुद्रः क्षपयते तिरस्कुर्वन्नेतत्स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवस्तवाज्ञामालम्ब्य क्षणचलितयोर्भ्रूलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे पूजा पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादोद्वहनमणिपीठस्य निकटे स्थिता ह्येते शश्वन्मुकुलितकरोत्तम् समकुटाः विरिञ्चिः पञ्चत्वं व्रजति हरिराप्नोति विरतिम् विनाशं कीनाशो भजति धनदो याति निधनम् वितन्द्रि माहेन्द्रि विततिरपि सम्मिलितदृशा महासंहारेऽस्मिन् विहरति सति पत्पतिरसौ जपो जल्पः शिल्पं सकलमपि मुद्राविरचना गतिः प्रादक्षिण्यक्रमणमशनाद्याहुतिविधिः प्रणामः संवेशः सपर्यापर्यास्तव भवतु यन्मे विलसितम् सुधामप्यास्वाद्यप्रतिभयजरा मृत्युहरणीम् विपद्यं ते विश्वे विधिशतमखाद्यादिविशदः कराळं यक्ष्वेळम् कबलितवतः का कालकलना न शम्भोस्तन्मूलं तव जननिताटङ्कमहिमा किरीटं वैरिं परिहर परिहरपुरः कैतभभिदः कठोरे कोटीरे स्खलसि जहिजं भारिमकुटं प्रणम्रे श्वेते भवनं भवस्याभ्युत् े तव परिजनोक्तिर्विजयते स्वदेहोद्भूताभिर्गृणिभिरणिमाद्याभिरभितो निषेव्ये नित्ये त्वामहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयनसमृद्धिं तृनयतो महासंवर्ताग्निर्विरचयति नीराजनविधिम्